तदमूर्ति श्रीमन्महागणाधिपतये नमः। श्रीगुरुभ्यो नमः। श्रीसरस्वत्यै नमः। हरिः ओम्। अस्य श्रीविश्वावसुनाम संवत्सरस्य उत्तरायणे शिशिरऋतौ माघमासे शुक्लपक्षे अद्य चतुर्थ्यां वासराद्वासरस्तु बृहस्पतिवासरे अद्यदिवसनक्षत्रे शतभिषानक्षत्रे महानक्षत्रे उत्तराषाढानक्षत्रे मकरस्थिते श्रीसूर्ये कुंभस्थिते चंद्रे मिथुनस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु ग्रहेषु यथा यथा स्थानानि तत्सु वरयान नाम योगे वणिजनामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्वर्यमाप्नोति वारादायुष्यवर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणात् कार्यसिद्धिं च पञ्चाङ्गफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत। शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम। स्वस्ति।